कृष्णाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः कुरुप्रजाभ्यो भजन्नः पशुभ्यः तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्याम् उत्तरायणे ग्रीष्मऋतौ महामाङ्गल्यप्रथमासोत्तमे पुण्यपवित्रे शुभे विघ्नता परिसमाप्त्यर्थम् महागणपतिस्मरणम् च करिष्मुतते नमः जाते रुद्रशिवातनूरघोरा पापकासिनी संतमया गिरिसंता विजाकसी जामि भुंगिरिसंत हस्ते विभर्गतवे शिवांगिरिद्रतांकुरुमाहि तमम्मा विजयन्धनु कपर्दिनो विशल्यो बाणवान्नुदाहार्याः सादृष्टो मृडत्वाङ्गन्धर्वा आखानस्त्वामिन्द्रस्त्वां बृहत्पति अम्मा जद्देवे कुत्र्यायुगन्तन्नो अत्पुत्र्याय मा नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरूथिने च नमः श्रुताय च श्रुतसेनाय देवता वरुणो देव कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि धीरस्तु उत्तरोत्तरवृद्धिरस्तु श्रीविश्वेश्वरः प्रसन्नोऽस्तु सत्या सन्तु यजमानस्य कामाः नमः पार्वतीपतये हर हर